తిరుమల వాస శ్రీ వెంకటేశ सायवर्षितानां देवस्याः मोक्षितानां देवस्याः द्वितीयपुत्राणां साय प्रतापरेड्डिनां देवस्याः धर्मपत्न्यानां मौनामृतानाम्याः सर्वब्रह्माणां चमस्तैर्जभय आयुरारोग्यैश्वर्याय विरुद्धत्तमिष्टकाम्यार्थफलसिद्ध्यर्थं श्री आनन्दवल्लिनायिका समेत श्री चिन्तलवेङ्कटरमण स्वामिनः अनुग्रहेण राजमार्गानुकूलाभिसिद्ध्यर्थं श्री चिन्तलवेङ्कटरमण स्वामिन् रथसप्तम्योत्सव काले अष्टोत्तर तुलसी पुष्पार्चनापं देवविश्वे बंगारगोत्रमण्डलस्याङ्गारेड्डिनां देवस्याः लक्ष्मीदेवमनाम्याः सकुटुम्बानां बालागोत्रमण्डलस्य बाला नागेश्वरेड्डिनां देवस्याः वासवाम्बानां देवस्याः उदयसिंहारेड्डिनां देवस्याः द्वितीयपुत्राणां अस्मित्नागरेड्डिनां देवस्याः मातानां लक्ष्मीदेवमनां देवस्याः सकुटुम्बानां यतीन्द्रगोत्रमण्डलस्याः नरसयनां देवस्याः जगदम्बानां प्रमाणाम्यान्मां विदितैकपालिकान्मां नरकादिवयपुत्रेमावं रतोऽसुराधायमां लोकादिमां देवां जयजवान् देवतार्जन्मां जगन्मां प्रदेशपाठ्यमावं ताडिपत्रे पुरनिवासाय श्री चिन्तलवेङ्कटरमणाय मङ्गलम् श्री चिन्तलवेङ्कटरमण स्वामी गोविन्द आरोग्यमाविधाज्योमानं महीयते धान्यं धनं श्रीर्वक्षस्वमायुष्यमारोग्यमाविधाज्योमानं महीयते धान्यं धनं वशं Pablo.